मक्षरम् परमं वेदितव्यम् त्वमस्य विश्वस्य परं निधानम् त्वमव्ययम् शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे त्वम् अक्षरम् परमम् वेदितव्यम् त्वम् अस्य विश्वस्य परं निधानम् त्वम् अव्ययः शाश्वतधर्मगोप्ता सनातनः त्वं, त्वं पुरुषः मतः क्षरं परमं वेदितव्यम् त्वमस्य विश्वस्य परं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोक्ता त्वमव्ययः शाश्वत सनातनस्त्वं पुरुषो मतो मे सनातनस्त्वं पुरुषो मतो क्षरं परमं वेदितं यन्त्वमस्य विश्वस्य परं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययशाश्वतधर्मगोक्ता सनातनस्त्वं पुरुषो मतो मे त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययशाश्वतधर्मगोक्ता सनातनस्त्वं पुरुषो मतो मे त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोक्ता सनातनस्त्वं पुरुषो मतो